सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। वर्तमाने वर्तितव्यं। कश्चन तरुणः सः सर्वदा कल्पनालोके विहरति स्म। कदाचित् तेन कश्चन स्वप्नः दृष्टः। स्वप्ने सः राजत्वं प्राप्तवान् आसीत्। प्रातः उत्थाय सः स्वस्य स्वप्नं सर्वान् श्रावितवान्। तथैव महाराजवत् व्यवहारम् आरब्धवान् च। यदा पिता किमपि कार्यम् आदिशत् तदा सः अवदत्, अहं महाराजः अस्मि, किं महाराजः स्वयं कार्यं कुर्यात् न खलु इति। पिता मौनम् आश्रितवान्। मात्रा यदा कार्यम् उक्तं तदा अपि तेन तदेव वचनम् उक्तं। माता तं शान्तस्वरेण बोधितवती। तस्य पत्नी अनुनयेन बोधितवती। तथापि तस्य एकमेव वचनम्, अहं महाराजः अस्मि, सामान्यः जनः इव राजा कार्यं न करोति इति। एषः कथं बोधनीयः इति गृहसदस्येषु केनापि न ज्ञातम्। यदा सर्वे चिन्ताक्रान्ताः आसन् तदा तस्य अनुजा अवदत्, अहम् एतं समीकरिष्यामि इति। मध्याह्नसमयः आगतः। अनुजा सर्वान् भोजनाय आहूतवती ऋते अग्रजात्। सर्वे भोजनम् आरब्धवन्तः। स्वस्य अनाह्वानं दृष्ट्वा नितरां क्रुद्धः सः तरुणः भगिन्याः समीपं गत्वा क्रोधेन अपृच्छत्, किमर्थं भोजनार्थम् अहं न आहूतः भवत्या इति। तदा अनुजा शान्ततया अवदत्, महाराजस्य भोजनं सामान्यं न भवति खलु, अन्यच्च तस्मै भोजनं दातुम् अप्सरसः किन्नर्यः वा आगच्छन्ति। महाराजः षड्रसोपेतं भोजनं कुर्यात्, न तु एतत् नीरसं भोजनं। सामान्यं भोजनं कृतं चेत् महाराजस्य प्रतिष्ठा अपगता भविष्यति इति। एतत् श्रुत्वा सः युवकः वस्तुस्थितिम् अवगतवान्। कल्पनालोके विहारात् कीदृशं कष्टं भविष्यति इति जानन् सः स्वस्य कर्तव्यम् अवगतवान्।